नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी जगदां बृहत्तम सूचनातान्त्रिक संघानाम् IT संघानां कोशः भवति कर्णाटकराज्यस्य राजधानी बेङ्गलूर् नगरं तथापि स्थलपरिमितेः गतागतसौकर्यस्य अभावात् गुरुतरप्रासादमूल्यात् जीवितव्ययात् च क्लेशकरे अन्तरीक्षे सञ्जाते सति अस्मिन् विषये नूतनप्रतिविधि परिहारसमस्याश्च निर्दिश्य कर्णाटक आभ्यन्तरमन्त्री श्री DK शिवकुमार महोदयः राज्यात् बहिः प्रान्तप्रदेशे बेङ्गलूर् मैसूर् देशीयपादायाः अन्तर्भाविनि बिदादिनगरे 9,000 एकर् भूमावेव ग्रेटर् बेङ्गलूर् इण्टग्रेटेड् टौन्शिप् इति नूतन IT कोशः निर्मातुं कर्णाटक सर्वकारः पद्धतिः आविष्करोति। बेङ्गलूर् नगरस्य संवर्धित परिवाहनसम्मर्दम् ऊनीकर्तुं वित्तपुरोगतिः आ राज्यं व्यापयितुं नूतन आशयद्वारा कर्णाटक सर्वकारः लक्ष्यीकरोति। मैसूर् मैङ्गलूर् हुब्ली धारवाड् शिवमोगा तुङ्कूर् प्रभृतिषु टायर् 2 टायर् 3 नगरेषु अपि आरभ्यमानानां स्टार्टअप् संरम्भानां कृते वर्धित आनुकूल्यानि च सर्वकारः वाग्दानं करोति। भूमिकरे 30% सौजन्यं दूरवाणी अन्तर्जाल करविषये 25% सौजन्यं च सर्वकारः वाग्दानं करोति च। पेशलदूरवाणी मेखलायाम् एकः नूतन भारत अङ्गः अपि समागतः अस्ति। इन्कल् टेक्नोलजी संघस्य अधीने वर्तमानस्य प्रथम पेशलदूरवाणी वोबिल् 1 एव अधीतदिने पेशलदूरवाणी विपण्याम् आगतः अस्ति। एपिक् हैपर् साङ्केतिकविद्यायामेव अस्य निर्मितिः। पेशलदूरवाण्याः अस्य प्रारम्भमूल्यं 22,000 रूप्यकात् आरभते। भारतपेशलदूरवाणी मेखलायां सुप्रसिद्ध अङ्गः इति ख्यातिः इण्टेल् टेक्नोलजी संघस्य अस्ति। दूरदर्शन डिस्प्ले पेशलदूरवाणी निर्माण मेखलायां च सुपरिचित नामं भवति इन्टेल् टेक्नोलजी संघस्य। धन्यवादः।